अग्ने कृतिकः शुक्रं पुरस्तात् ज्योतिरवस्था प्रजापते आपः पुरस्ता ओषधयो वस्ता प्रजापते तोमास्येन्वका विदता पुरस्ता वयन्तो वस्तात् मित्रस्य बाहु मृगवय पुरस्तात् पुनर्वसु पातः पुरस्ता आर्द्रम् अवस्था बृहस्पतेस्तिष्यः जुहत पुरस्ता यजमान अवस्था बृहस्पते सर्पाणाम् आशिषः अभ्यागच्छन्त पुरस्तात् अभ्यानचन्द्रो वस्तात् पितॄणां मगाः दन्तः पुरस्तात् उपभ्रंशो वस्तात् पर्यन्नः पूर्वे पगुनि जाय पुरस्ता मृषभो वस्ता अघस्योदरे भवतः पुरस्ता वहमान अवस्था देवस्य सवितुर्हस्तः प्रसवः पुरस्ता समिरवस्ता इन्द्रस्य चित्रा वृतं पुरस्ता सत्यं वस्ता वायुनिष्ठ्या प्रतति पुरस्ता सिद्धिरवस्था
इंद्राग्नि शाखे युद्धान परस्तात् कृष्णमाना अवस्था मित्रस्यानुरादः अभ्यारोहत् परस्तः अभ्यारूढम् अवस्था इन्द्रस्य रोहिणी क्षणात् पुरस्तात् अतिक्षणात् अवस्थात् निवृत्त्यैर्वरणे प्रतिभञ्जन्तः परस्तात् प्रतिशृण्वन्तो वस्ता अपम्पूर्वाषाढः वर्चो पुरस्तात् विश्वेशं देवानां पुत्रः अभिजयत् परस्तात् अभिजितम् अवस्था विष्णोश्रोणमानः पुरस्तात् पन्थावस्ता वसूनां श्रविष्टः भूतं परस्तात् इन्द्रस्य शतभीषक् विश्ववचः परस्तात् विश्वचित्ति अवस्था इन्द्रस्य शतभीषक् विश्ववचः अजस्यैकपद पूर्वे पुष्टपद वैश्वानरं पुरस्तात् वैश्वावसवम् अवस्था अहिर्भग्नियस्योदरे अभिषिञ्चन्तः परस्तत् अभिशृण्वन्तो वस्ता उष्णो वेवति गावः परस्तत् वत्सा अवस्था अश्विनोरश्वयुज ग्रामः पुरस्तात् सेनावस्तात् अश्विनोरश्वयुज
यमस्यापफलने अपकर्षन्तप्रस्ताद् अपवहन्तो वस्ता श्री तैत्तिरीय ब्रह्मणस्य नक्षत्र सूत्र संपूर्णम्।